परिपूर्णोदस्तनयाध्यानावाहनादिषोडशोपचारपूजा भगवान् सर्वात्मकः गोदा रङ्गनाथस्तां देवता श्री सीता लक्ष्मण हनुमत्समेत रामचन्द्र देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु। ओम प्रियात्यानन्दरायाय सर्वस्तोमाचरात्र उत्तममहद्भवति सर्वस्याप्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयति पुरस्तादित्यारुद्रावसवस्सनं दधाम्बर ब्रह्माणावसमेधयज्ञैः कृतेरत्वं धनवावर्धयस्व सत्याः सन्तु यजमानस्य कामाः श्रियमेवावरुन्धे शीते वाते पुनर्निवेद्याः क्षेमा वै राष्ट्रस्य सीतावातः क्षेममेवावरुन्धे। अस्केयमानस्यास्मिन् ग्रामे सर्वेषां भक्तजनानां क्षेमस्थैर्यधैर्यवीर्यविजयाभयायुराराध्य ऐश्वर्याभवर्धन्तो महान्तो गृह्णन्तु। सर्वेषां भक्तजनानां श्रीगोदारङ्गनाथस्वामिदेवता परिपूर्णानुग्रहकटाक्षसिद्ध्यमस्तु। सर्वेषां भक्तजनानां श्री सीता लक्ष्मण हनुमत्समेत रामचन्द्रदेवता परिपूर्णानुग्रहकटाक्षसिद्ध्यमस्तु। अयं धर्मः उत्तरोत्तराभिवृद्धिरस्तु। लोकाः समस्ताः सुखिनो भवन्तु। సామూహిక విష్ణు సహస్రనామ పారాయణ ప్రారంభిస్తున్నాం. అది 12 సార్లు చేయాలని చెప్పేసి ప్రతి సంవత్సరం కూడా చేయడం ఒక ఆనవాయితీగా వస్తుంది. అవున భక్తులు ఉత్సాహవంతులు పాల్గొని దర్శన వారు అందరూ కూడా చక్కగా కూర్చొని ఆ కార్యక్రమాన్ని ప్రారంభించవలసిందిగా వైకుంఠంలో వెళ్ళిన తర్వాత మనం శ్రీశక్తుని స్వామివారిని సృష్టించడం అనేటువంటిది చాలా విశిష్టమైనటువంటి కార్యక్రమం. కావున భక్తులు సదవకాశాన్ని వినియోగించుకొని కార్యక్రమంలో పాల్గొని జయప్రదం చేయవలసిందిగా. జై బలో గోదా రంగనాథ స్వామికి జై, రాజా రామచంద్ర మహారాజుకి జై, రాజిత సీతామాయికి జై, పవన సుత హనుమానికి జై. మేలుకొనే మమ్మో ఏలుకోవయ్యా వెదజల్లిన సాది విరపోసిలు వింటినలాగే మరచుతున్నెదలు ఎదుమెదలు రేగి వేగినది వేలాయ తోయులకు రేగి వేగినది వేలాయ తోయులకు పకుపికెంబులు గైకొనే గెలుమో పదుల దేవులు నిన్ను వర్గంబుకోని మహర్షి పొంగబులు దిగులుగా పాడు తుంబులు నారగములు నీ సేవకై వచ్చి నిలచి ఉన్నారు సకుటుంబము కసురేశ్వరులు. నీ సేవకై వచ్చి నిలచి ఉన్నారు సకుటుంబము కసురేశ్వరులు. కానుకలు గైకొని మనసాల సాగి ఉన్నారు. నేడుకో శ్రీరంగ మేడుకోవయ్యా మేడుకోవయ్యా మేడుకోవయ్యా. జై రంగనాథ స్వామికి. अस्मद्गुरोर्भगवतोस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये. माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयामः. रामकृष्णकुलपते स्वकुलाभिरामं श्रीभद्रगलं देवं प्रणमामि मूर्ध्ना भूतं सरश्च महदाभयभट्टनाथ श्रीभक्तिकारपुरशेखरयोगिवाहान् भक्ताङ्गिरेण परकालयतीव्रमिश्रां श्रीमत्पराङ्कुशगुणं प्रणतोऽस्मि नित्यं. हरिः ओम्. अथ श्रीलक्ष्मीअष्टोत्तरशतनामस्तोत्रम्. देव्यो उवाच देवदेव महादेव त्रिकालज्ञमहेश्वर अष्टोत्तरशतं लक्ष्म्याष्टोत्तरविद्याविकस्वतः. ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं सर्वपापविनाशनं सर्वदारिद्र्यशमनं श्रवणां मुक्तिमुक्तिदम्. दुर्लभं सर्वदेवानां
पद्मादीनां परन्तानां विधीनां विशदायकं समस्तदेव संक्षेम्यमणिराजसुचिरं हिमग्रवरोक्तेन देवी प्रत्यक्षदायकं नवविद्याधरवंशानि समानगमनां शृणु अशोकजलशिखा महालक्ष्मीदेवता देवी जगन्नाथेश्वरी वन्दे पद्मनाभं मौवाभ्यां हस्ताभ्यां मणिगणैनागरे भूषणं भक्ताभिचन्द्रप्रदां हरिहरं ब्रह्मादिविश्वेभ्यः आशे मन्त्रशङ्करमन्त्रविजयं सदाशिवे सरस्वती सरोजहस्ते धवतां सततमायस्वे भगवती हरिवल्लभे मनोज्ञे गजमा विभूतेश्वरी नमामि परमात्मिकां वाचां पद्मालयं पद्मां शुचिं स्वाहां सदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अधिनित्यं गीतां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवां अनुकूलवरां हरिवल्लभां अशोकामलां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां कर्मं लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चन्द्रभुजां चन्द्ररूपां विधिरां बिन्दुशेखरां आधारजननीं पुष्टिं शिवां शिवहरीं सतीं विमलां जननीं पुष्टिं दारिद्र्यनाशिनीं वीर्यपुष्करणीं शान्तां शुक्लमाल्याम्बरं श्रियं भास्करीं देवजयां यशस्विनीं वसुधारां गुणारां हरिणीं हेममालिनीं धनधान्यसिद्धिं त्रैणसौम्यं शुभप्रदां गृहवेशकदानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रवहारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां महाभुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजकन्यां श्रीरङ्गदानेश्वरीं काशीभूतसहस्रदेवं श्रीमन्मन्त्रराक्षरत्वविभवत्सर्वेश्वरं मां त्रैलोक्यकुटुम्बिनीं सरस्वतीं वन्दे मुकुन्दप्रियां मातन्नमामि कमले कमलायताक्षी श्रीविष्णुत्तमवासिनी सुमातः क्षीरोदरे कमलकोमलगर्भगौरी लक्ष्मी क्षीरसस्तं ममतां शरण्ये त्रिकालज्ञे विद्वाषद्मा सम्मुखे प्रिया दारिद्र्यदर्शनं कृत्वा सर्वमाप्नुर्भियन्तः देवी नाम सहस्रेषु पुण्यमक्षोदरशरणं येन शिववाप्नोति कोटिजन्मदरिद्रतः गुरुवारे च तं धीमान् पठेद्वत्सरमाश्रमम् अष्टेश्वर्यमवाप्नोति कुबेरनिकुञ्जले दारिद्र्यमोचनं नाम स्तोत्रमवापरं शतं येन शिवमवाप्नोति कोटिजन्मदरिद्रतः मुक्ता विप्लाम्बोगानस्य सायुज्यमाप्नुयात् प्रातःकाले पठेदिच्छं सर्वदुःखोपशान्तये पठतुष्टिश्रिये देवी सर्वाभरणभूषिता इति श्रीदेवतार्पणमस्तु हरि पराशरात्मजं वन्दे सुखदापत्रपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय सुखाय नित्याय परमात्मने सरैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते तस्मै दुष्टाधर्मादशेषेण पावनानि च सर्वतः युधिष्ठिरः पुनरेवाभ्यभाषत युधिष्ठिर उवाच
दैवतं लोके किं वा एकं परायणं सोऽन्तर्गतमत्यन्तं प्राप्नुयामानवासुमं सर्वधर्माणां भवतः परमो मतः किं च कन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तपुरुषोत्तमं सुभद्नाम सहस्रेण पुरुषस्ततोऽन्यः तमेव चात्रयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायेत् सुवर्णमस्यञ्च यजमानसमेतः अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवर्नित्यं सर्वदुर्गादिगो भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरजेन सदा परमं यो महद्वेद परमं यो महत्तमः परमं यो महद्ब्रह्म परमं यत्परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो देवता यतः सर्वाणि भूतानि भवन्त्यादिर्लाभमे यस्मिन् च प्रलयं याति पुनरेव विवक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोः नाम सहस्रं मे सुस्वाहवयामहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिर्परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः चन्द्रो दुष्टस्तदा देवो भगवान् देवकीसुतः अमृतं शुद्धभो बीजं शक्तिर्देवकी नन्दनः हृदयं तस्य शान्तदेवी नियुज्यते विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णुमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुसृतः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतं सुभगवान् देवकी नन्दनं सस्येतिः पूर्ववत्सो मनो देवैः परमो मन्त्रः षड्वर्णप्रतिशीलकीर्तिवीरम् सार्गतस्वागताधरैर्यच्छ्रम् रामपाणिरक्षोभैर्यनेत्रम् सामगस्वामीतिभद्रम् आनन्दं परब्रह्मेत्योनिः सुदर्शनकालयति मनः श्रीविश्वरूपैर्यज्ञानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपेति योगः ज्ञानम् श्रीयोगधर्मप्रदेशे सुमनिवसत्यैकते मोक्षितानां मालावृत्तासनत्वपरिगणितैर्मोक्षितैर्मण्डिकाः सुप्रैरप्रैरदप्रैरुपरिविदक्षितैर्मुक्तपीयूषवर्षैः आनन्दीनपुनीयावसरिवचनावसरसमाधिभूतः गोपालौ यस्य नाभियुतरसंसर्गसंयोजयैः महावासविरोधौ मुकुन्दगतो यस्य वासुदेवमुद्री आनन्दसमयस्विष्णुसंसरणगतो गोविन्दैकैकते चैत्रं ब्रह्मनिलयं त्रिभुवनौषधं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नेत्रश्यामं पीतकौशेयवासं श्रीवत्सनामं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सचक्रं शरीरकुण्डलं सपीतवस्त्रं सजीवलेक्षणं सहारवक्षसरसोऽभिकौस्तुभं नमामि विष्णुं शिरसा धृतभुजं छायायां वार्यादश्चारेमसिंहासनोपरि आसीनमम्बुधश्याममायताक्षमलङ्घ्नं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विष्णुस्पष्टिस्वशक्तारो भूतभव्यवद्भुः
भूतकृद्भूतभुस्भावो भूतात्मा भूतभावनः विष्णुशक्तालो भूतभव्यपवक्त्रभुः भूतकृद्भूतभुस्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुष साक्षी क्षेत्रज्ञोक्षर एव च योगो योगविधानेन प्रधान पुरुषेश्वरः महासिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानुभूता निर्विण्यव्ययः सम्भवो भावनो भर्ता प्रभवो प्रभुरीश्वरः स्वयं भूषण्पुराधिक्य पुष्कराक्षो महास्वनः अनादिनिर्भोदाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो परप्रभुः विश्वकर्मा मनुस्मर्शा सविष्टस्तविरोध्वः आग्राह्यशास्त्रकृष्णो लोहिताक्षरपदधरः नरभूतस्य रुद्रामा पवित्रं मङ्गलं परम् ईशानः प्राणो ज्येष्ठशेषः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञाकृतिरात्मवान् सुरेशः संवत्सरो सर्वरक्षकः अजय सर्वेश्वर सिद्धा सिद्धि सर्वाधिरक्षितः उषाकमीरमेरात्मा सर्वयोगविरुचितः वसुर्वसुमना सत्या समात्मा समितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाच्युतिः रुद्रो बहुशिरा बभ्रो विश्वयोनि शुचिस्रवः अमृतशास्त्रदत्तानुवरारोह महातपः सर्वदा सर्वविद्वानो विश्वक्षेमो जनार्दनः एको वेदविदव्यङ्गो वेदाङ्गो वेदवित्तभिः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंशः चतुर्भुजः याधिष्ठो भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्वो रुदात्मा नमो नमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः महेक्षितमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृतो सर्वदुष्सिंहः सन्दाता सन्धिमान्तिरः अजो दुर्मर्शनशास्त्रा विश्वसात्मा सुरारिः गुरुर्गुरुतमो रामः सत्यपराक्रमः निमिषो निमिषस्सर्वे वाचस्पति उदारधीः अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सप्रवर्धनः सहस्रवर्चको वह्नि हरियोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वविभुः सत्कर्ता सत्कृतस्साधु नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशिष्टबुद्धिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः ऋषाली ऋषभो विष्णु ऋषपर्वा वृषोदरः वर्धनो वर्धमानश्च वीर्यः सुसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसु नैकरूपो बृहद्रूपः जिगविष्णः प्रकाशनः ओजस्तेजो द्विधरः प्रकाशात्मा प्रतापनः बुद्धस्पृच्छाचरोऽलङ्कार चन्द्रः शुम्भाकरद्वितीः अमृतांशु भगवानु शशिविदुत्सुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः नैकमायो महाजनः अदृश्यो यज्ञरूपस्य सहस्रविदो विशिष्टशिष्येष्टा शिखण्डीनौषो वृषः क्रोधः क्रोधपुस्तकः विश्वबाहुर्महीधरः अर्चितप्रणितप्राणः प्राणदो वासवानुजः अपानिशिरदिष्टानाः अप्रमत्तप्रतिष्ठितः सर्वधरो दुर्यो वरदो वायुवाहनः वासुदेवो ब्रह्मादिदेव पुरन्दरः अशोकस्वारणकारः दूरशौरिजनेश्वरः अनुकूलसभात्मः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत्
महावीरो रुद्रात्मा महाशोकर्णध्वजा अतुलश्वरो भीमा समयज्ञो हरिर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः शिक्षरोहितो मार्गो हेतुर्दामोदरसः मणिकरो महाभागो वेगवानकाशः उद्भवचो मनोदेवा श्रीरमणेश्वरः कारणं कारणं कर्ता विगतपापहनो ध्रुवः व्यवसायो व्यवस्थान संस्थानस्थानतो ध्रुवः परदीपरमस्पत्वा दुष्टपुष्टसुमेषणः रामो विरतो मार्गो नेयो नयो नयः वीरकीर्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणदर्पणवद्भुतो हिरण्यगर्भो व्याप्तो वायुरदोक्षजः ऋतुस्वरकाल परमेष्टि परिग्रह उग्रमर्मस्वरो लक्ष्यो विश्रामो विश्वदक्षिणः विश्वारसावरसान् वेद्यमव्ययम् आदिवोरतो महाकोशो महाभोगो महाधनः अनिर्विण्णसनिष्ठो भूधर्मयुक्तो महापरः नक्षत्रे विनक्षत्रे जवान् श्यामस्वमीयः यज्ञविघ्नो यज्ञश्च प्रतिसप्तमं तथागतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुमुखः सुक्षा सुघोषः सुखदः मनोहरो विचन्द्रोदो वीरबाहुविचारणः वामनस्पौषो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरत्नगर्भो धनेश्वरः धर्मदुर्धर्मदुर्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशो विधाता कृतलक्षणः दवस्त्रीणि सर्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेषु देवरुद्रो उत्तरो गोपदेवोक्ता ज्ञानगम्यपरातनः श्रीरभूतभृद्वोक्ता कपित्रो भूरिदक्षिणः सोमपौर्णतपस्सोमा पुरुषत्तमः विनयोजयसक्षसतो जीवो विनयसाक्षी मुकुन्दो मितविक्रमः अम्बोधिरनन्दात्मा महोदधिशयो नतः अजो महाज्ञानमोदः आनन्दोनन्दनोनन्द सत्यधर्मा त्रिविक्रमः वाणशेखराचार्य कृतज्ञो मे जनीपतिः विप्रदश्रीशाध्यक्षो महासुन्दरकृताङ्ककृत् महाबलाहो गोविन्दाश्रीकाङ्गतिः गुह्यो गभीरो दानो गुप्तचक्रराधरः वेदास्वान्योचितकृष्णो दृढसङ्कर्षणोत्तः वरुणो वारुणो वृक्षा पुष्कराश्व महाबलः भगवानन्दे वनमालीलायितः आदित्यो ज्योतिरादित्य सहिष्णुतः सुरपाकण्डपरसुधारिणोदरिणक्षतः दिवसो वाचस्पतिरयोजितः विषामासामगस्सामा निर्वाणं देशजं विषक् सन्न्यासकृत्यमश्चान्तो निष्ठाशान्तिपरायणं सुवादशान्तिदस्वस्ता सुमुदर्पुवलेशया गोविन्दो गोपतिगोक्ता सुषभाक्षो कृशप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत्यः श्रीवत्सवक्षा श्रीवास श्रीमती श्रीमताम्बरः श्रीधर श्रीनिवास श्रीनिधि श्रीविभावनः श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वर्गस्वर्गसितानन्दो नन्दिज्योतिषणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्न संशयः उदीर्ण सर्वतच्चक्षो रणिचर्चाकृतस्य भूषयो भूषणो भूतिर्विशोक्तशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिर्दोषजगदाः कालनेमिनिहारियः सौरिष्ठोजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवादेशवाहरि कामदेव कामपाल कामी कान्तकृतागमः अनिर्देशो भूयिष्ठो वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्रामणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महाश्रेय महारगः महाव्रतमहायज्ञ महायज्ञो महाहविः सर्वस्तवप्रियस्तोत्रं सुधिस्तोत्रारणप्रियः पूर्णमुरैरामुण्यमुनिर्दीर्घनाथः नमो द्रवस्ये चकरो वसुरेखा वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनाहवे
सप्तति सप्तति सप्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवासस्यामः भूतावासो वासुदेव सर्वासुदेयो नरः दर्पः दर्परो दृप्तो दृप्तरोदाहराजितः विश्वमूर्ति महामूर्ति दीर्घमूर्तिमूर्तिमान् अनेकमूर्ति अव्यक्त समूर्ति सदानः एको लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाको वराङ्गचन्दनादयि वीरः विश्वशून्यो गताशीलचलच्चलः अमानिमानदो मान्यो लोकस्वामी विलोकजु सुवेदामेधोधन्या सत्यमेधाधराधरः तेजो विजोदुशिखरः सर्वशक्तमुदामरः नग्रहो निग्रहो व्यग्रो नैकशृङ्गो निराकरः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहः चतुर्जली चतुरात्मा चतुर्भावा चतुर्वेदविवेकवान् समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुभाङ्गो लोकसारङ्गः सुतन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महाघर्षो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यः पावनो निरः अमृतांशो तपसो सर्वज्ञः सर्वतोमुखः सुरगणः यज्ञो दोरुम्बरो सप्तः चाणूरान्तरिभूषणः सहस्राक्षी सप्तजिह्वा सप्तैधा सप्तवाहनः बहुतिगणगोचितिको भयकृद्भयनाशनः अनुर्वक्षुचक्षूरो गुणगुणिर्मोहमान् अच्युतस्वर्जितस्वास्य प्राज्ञः सोमंशवर्धनः भारवृत्तरितो योगी योगीशः सर्वकामः आश्रमश्रवणक्षामः सुवर्णो वायुवाहनः दलकरो दलवेयो दलभोगविशाखः अपराजितः सर्वसो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियादोषः प्रियपृथ्वीतिवर्धनः विहाय सदति ज्योति सुरुचिर्भुतबुद्धिको रविविलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतमुद्भोक्ता सुखदो नैकलोचनः अनिर्विण्य सामर्षि लोकाधिष्ठानमद्भुतः सदा सनातनः कविरः स्वस्ति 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 दक्षिणः अरोग्रमुदयी चक्रे विक्रमोदितशासनः शतादिनाशकः श्रीशर्वलीकः अक्रूरकेशो दक्षो दक्षिणशिवनामरः विद्वत्तमो वीरवय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणसंस्थो जीवनमवयवत्सः अनन्तरूपो नमश्री चितमन्त्रयामः वीरात्मा विनिशो व्याधिशोदितः अनादिपूर्वो लक्ष्मी सुवीरो विश्रान्तः जन्मो जनजन्मादि भीमो भीमपराक्रमः आधारके योदाता पुष्पहासा प्रजाकरः ऊर्ध्वसत्पदाचारः प्राणदर्पणवत्मनः प्रमाणं प्राणनिलयः प्राणजीवनः सर्वं तत्त्वविवेकात्मा जन्म मृत्युजराशिवः पूर्ववस्वस्वस्वारा कविता प्रपितामहः यज्ञो यज्ञवतीयज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्यज्ञवृद्यज्ञी यज्ञवृद्यज्ञसाधनः यज्ञान्तकृद्यज्ञकुशमन्नमन्माददेव च आत्मयोनि स्वयंव्यापो वैशानसामगायनः देवकीनन्दनः स्रष्टा चिकीर्षा पापनाशनः शङ्खपुन्मन्दवीचक्री शान्तजन्वागदाधरः नन्दाङ्गवाणि रक्षोभ्यः सर्वप्रहरणायकः शङ्खपुन्मन्दवीचक्री शान्तजन्वागदाधरः नन्दाङ्गवाणि रक्षोभ्यः सर्वप्रहरणायकः श्रीशङ्करायो नमः इति वनमाली गदी शान्ति सञ्ची शक्ति चनन्दति श्रीमान् नारायणो विष्णुः वासुदेवो विरक्षतु वनमाली गदी शान्ति सञ्ची शक्ति चनन्दति।